श्री संकटनाशन गणेशस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यमायुष्कामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थे लभते विद्यां धनार्थे लभते धनम् पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिम्। जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम गणेशस्तोत्रम्। ॐ श्रीऋणविमोचन महागणपतिस्तोत्रम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। इति ऋणविमोचन महागणपतिस्तोत्रम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीश मुखपङ्कज पद्मबन्धो
శ్రీశాదిదేవ గణపూజిత పాదపద్మా వల్లీసనాథ మమ దేహి కరావలంబం దేవాదిదేవనుత దేవగణాధినాథ దేవేంద్రవంద్య మృదు పంకజ మంజుపాద దేవర్షి నారద మునీంద్ర సుగీత కీర్తే వల్లీసనాథ మమ దేహి కరావలంబం నిత్యాన్నదాన నిరతాఖిల రోగహారి తస్మాత్ ప్రదాన పరిపూరిత భక్త కామ శ్రుత్యాగమ ప్రణవవాచ్య నిజ స్వరూప వల్లీసనాథ మమ దేహి కరావలంబం క్రౌంచాసురేంద్ర పరిఖండన శక్తిశూల పాశాది శస్త్ర పరిమండిత దివ్యపాణి శ్రీకుండలీశ ధృతతుండ శిఖీంద్రవాహ వల్లీసనాథ మమ దేహి కరావలంబం దేవాదిదేవ రథమండల మధ్యవేద్య దేవేంద్రపీఠ నగరం దృఢచాపహస్తం శూరం నిహత్య సురకోటిభిరీడ్యమానా వల్లీసనాథ మమ దేహి కరావలంబం హారాదిరత్నమణియుక్త కిరీటహార కేయూరకుండల లసత్కవచాభిరామ హే వీర తారక జయామర బృందవంద్య వల్లీసనాథ మమ దేహి కరావలంబం పంచాక్షరాది మనుమంత్రిత గాంగతోయై పంచామృతై ప్రముదితేంద్ర ముఖైర్మునీంద్రై పట్టాభిషిక్త హరియుక్త పరాసనాథ వల్లీసనాథ మమ దేహి కరావలంబం శ్రీకార్తికేయ కరుణామృత పూర్ణ దృష్ట్యా కామాదిరోగ కలుషీకృత దుష్ట చిత్తం భక్త్వా తు మామవ కళాధర కాంతి కాంత్యా వల్లీసనాథ మమ దేహి కరావలంబం సుబ్రహ్మణ్య కరావలంబం పుణ్యం ఏ పఠంతి ద్విజోత్తమః తే సర్వే ముక్తిమయాంతి సుబ్రహ్మణ్య ప్రసాదతః సుబ్రహ్మణ్య కరావలంబమిదం ప్రాతురుత్థాయ యః పఠే కోటి జన్మ కృతం పాపం తక్షణాదేవ నశ్యతి స్కంద ఉవాచ రుణగ్రస్త నరాణాం తో రుణముక్తి కథం భవేత్ బ్రహ్మోవాచ వక్ష్యేహం సర్వలోకానాం హితార్థం హితకామదం అస్య శ్రేయంగారకస్తోత్ర మహామంత్రస్య గౌతమ ఋషిః అనుష్టుప్ ఛందః అంగారకో దేవతా మమ రుణ విమోచనార్థే జపే వినియోగః ధ్యానం రక్తమాల్యాంబరధర శూలశక్తి గదాధరః చతుర్భుజో మే షగతో వరదశ్చ ధరాసుతః అథ స్తోత్రం మంగళో భూమిపుత్రశ్చారుణహర్తా ధనప్రదః స్థిరాసనో మహాకాయः సర్వకర్మావబోధకः లోహితో లోహితాంగశ్చ సామగాయే కృపాకరः ధర్మరాజः కుజో భౌమో భూమిజో భూమినందనः అంగారకో
प्राप्नोत्यसंशयम् रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदकृतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चाद् वामपादेन संस्पृशन् एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत् भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम मूलमन्त्रः अंगारक महीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेष ऋणमाशु विमोचय अर्घ्यम् भूमिपुत्र महातेजस्वेदोद्भव पिनाकिनः ऋणात्तस्त्वां प्रपन्नोऽस्मि गृहाणाख्यं नमोऽस्तु ते इति ऋणविमोचन अंगारकस्तोत्रम् मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभासुनाशकं नमामि तं विनायकम् न ते तरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न ताधिकापदुर्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातकी हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् इति श्रीमत्शङ्कराचार्यकृत
श्रीगणेशपञ्चरत्नस्तोत्रं सम्पूर्णम्। श्रीसुब्रह्मण्यभुजङ्गम् सदा बालरूपापि विघ्नात्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्यमान्य विधीन्द्रादिमृग्या गणेशाभिधामे विधत्ता श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदये द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम्। मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चेत्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम्। यदा सन्निधानं गतामानवामि भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यथाब्धे स्तरङ्गालयं यान्ति तुङ्ग तथैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्ति नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तम्। गिरौ मन्निवासे नरायेधिरूढ सदा पर्वते राजते तेधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढ सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहन्तम्। लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। रणध्वंसके मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे। सुवर्णाभदिव्याम्बरैर्भासमाना पणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन वेद्योतमाना कटिं भावये स्कन्दते दीप्यमाना। पुलिन्देशकन्याघना भोगतुङ्ग स्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोर स्वभक्तावने सर्वदा सानुरागम्। विधौ क्लुप्तदण्डान् स्वलीलाधृताण्ड निरस्ते भशुण्डान् विशत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्ड सदा ते प्रचण्डान् श्रये बाहुदण्डान्। सदा शारदा षण्मृगाङ्काय स्युः समुद्यन्त एव स्थिताश्चेत् समन्तात् सदा पूर्णबि
विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यं दिशो द्वादशस्वीक्षणेषु मयीषत्कटाक्षसकृत्पातितश्चे भवेत्ते दयाशीलकानामहानिः सुताङ्गोद्भवो मेऽसि जीवेति षट्धा जपन्मन्त्रमीशो मुदा जेघ्रतेयान् जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिराम चलत्कुण्डलश्रीलसत्कण्डभागः कटौ पीतवासाकरे चारुशक्ति पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्त्रान् प्रसार्य वयत्यादराच्छङ्करे मातुरं कात् समुत्पत्यतातं श्रयन्तं कुमारं हराश्लेष्टगात्रं भजे बालमूर्तिम् कुमारे ससूनो गुहस्कन्दसेनापते शक्तिपाणे मयूराधिरूढ पुलिन्दान्पजाकान्तभक्तातिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रियेणष्टसन्ध्ये विचेष्टे कफोत्कारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं त्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपादहच्छेन्धिभिं धीति मां तर्जयत्सु मयूरं समारोह्य माभैरिति त्वं पुरशक्तिपाणेर्ममायाहि शीघ्रम् प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकसिंहवक्त्रस्य दैत्यः ममान्तःहृदि स्थं मनक्लेशमेकं नाहंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयास प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते दृशिस्कन्दमूर्ते श्रुतौ स्कन्दकीर्तेर्मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावा मुनीनामुताहो नृणां भक्तिभाजमभीष्टप्रदा सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहादेवमन्यं न जाने न जाने कलत्रं सुता बन्धुवर्गपशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्त स्तुवन्तो भवन्तं स्मरन्त
पुत्रश्च ते सन्तु सर्वे कुमार मृगा पक्षिणो दंशकाये च दुष्टा तथा व्याधयो बाधकाये मदङ्गे भवच्चक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतात क्षमस्वापराधं समस्तं महेश नमः केकिनेशक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदाने शसूनो भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं य पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायु लभेत् स्कन्दसायोच्यमन्तेन रसः इति श्रीपरमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतकृतौ श्रीसुब्रह्मण्यभुजङ्गम् अष्टोत्तरशतनामस्तोत्रम् महीसुतो महाभागो मङ्गलो मङ्गलप्रदः महावीरो महाशूरो महाबलपराक्रमः महारौद्रो महाभद्रो माननीयो दयाकरः मानदोमर्षणक्रूरस्तापपापविवर्जितः सुप्रतीपस्सुताम्राक्ष सुब्रह्मण्यसुखप्रदः वक्रस्तम्भादिगमनो वरेण्यो वरदः सुखी वीरभद्रो विरूपाक्षो विदूरस्थो विभावसुः नक्षत्रचक्रसञ्चारी क्षत्रपक्षात्रवर्जितः क्षयवृद्धिविनिर्मुक्तः क्षमायुक्तो विचक्षणः अक्षीणफलदचक्षुर्गोचर शुभलक्षणः वीतरागो वीतभयो विज्वरो विश्वकारणः नक्षत्रराशिसञ्चारो नानाभयनिकृन्तनः कमनीयोदयासार कनत्कनकभूषणः भयघ्नो भव्यफलदो भक्ताभयवरप्रदः शत्रुहन्ता समोपेत शरणागतपोषकः साहससद्गुणाध्यक्षः साधुः समरदुर्जयः दुष्टदूरशिष्टपूज्यः सर्वकष्टनिवारकः दुश्चेष्टवारको दुःखभञ्जनो दुर्धरो हरिः दुःस्वप्नहन्ता दुर्धर्षो दुष्टगर्वविमोचकः भरद्वाजकुलोद्भूतो भूसुतो भव्यभूषणः रक्ताम्बरो रक्तवपुर्भक्तिप्रदायकः
सर्वविद्याविशारदः तार्किकस्तामसाधारस्तपस्वी ताम्रलोचनः तप्तकाञ्चनसङ्काशो रक्तकिञ्जल्कसन्निभः गोत्राधिदेवो गोमध्यचरो गुणविभूषणः अश्रुगङ्गारको वन्ति देशाधीशो जनार्दनः सूर्ययाम्यप्रदेशस्थो यौवनो याम्यदिङ्मुखः त्रिकोणमण्डलगतस्त्रिदशाधिपसन्नुतः शुचिः शुचिकरः शूरो शुचिवस्य शुभावहः मेषवृश्चिकराशेषो मेधावीमितभाषणः सुखप्रदः सुरूपाक्ष सर्वाभीष्टफलप्रदः। इति श्री अङ्गारकाष्टोत्तरशतनामस्तोत्रम्। शिवयोस्तनुजायास्तु श्रितमन्दारशाखिने शिखिवर्यतुरङ्गाय सुब्रह्मण्याय मङ्गलम् भक्ताभीष्टप्रदायास्तु भवरोगविनाशिने राजराजादिवन्द्याय रणधीराय मङ्गलम् शूरपद्मादिदैतेय तमिश्रकुलभानवे तारकासुरकालाय बालकायास्तु मङ्गलम् वल्लीवदनराजीव मधुपाय महात्मने उल्लसन्मणिकोटिरभासुरायास्तु मङ्गलम् कन्दर्पकोटिलावण्यनिधये कामदायिने कुलिशायुधहस्ताय कुमारायास्तु मङ्गलम् मुक्ताहारलसत्कण्ठराजये मुक्तिदायिने देवसेनासमेताय दैवतायास्तु मङ्गलम् कनकाम्बरसंशोभिकटये कलिहारिणे कमलापतिवन्द्याय कार्तिकेयाय मङ्गलम् शरकाननजाताय शूराय शुभदायिने शीतभानुसमास्याय शरण्यायास्तु मङ्गलम् मङ्गलाष्टकमेतद्ये महासेनस्य मानवाः पठन्ति प्रत्यहं भक्त्या प्राप्नुयुस्ते परां श्रियम्। इति श्री सुब्रह्मण्यमङ्गलाष्टकम्। विघ्नेश्वरस्वामी विद्याप्रदाता विघ्नेश्वरस्वामी विद्याप्रदाता विघ्ननिवारक विजयसन्धाता विघ्ननिवारक विजयसन्धाता विघ्नेश्वरस्वामी विद्याप्रदाता विघ्ननिवारक विजयसन्धाता विघ्नेश्वरस्वामी विद्याप्रदाता
పార్వతీ నందన భక్త ప్రసన్న సర్వశుభకరుడ నిర్వికారుండ పార్వతీ నందన భక్త ప్రసన్న సర్వశుభకరుడ నిర్వికారుండ స్మిత శోభితానన శ్వేత యశస్వి శతపత్ర పూజిత శాంతికారకుడ స్మిత శోభితానన శ్వేత యశస్వి శతపత్ర పూజిత శాంతికారకుడ విఘ్నేశ్వర స్వామి విద్యా ప్రదాత విఘ్న నివారక విజయ సంధాత విఘ్న నివారక విజయ సంధాత విఘ్నేశ్వర స్వామి విద్యా ప్రదాత ప్రణవస్వరూపుడ ప్రణుతింతునయ్యా గణపతి దేవుడ కరుణింపుమయ్యా ప్రణవస్వరూపుడ ప్రణుతింతునయ్యా గణపతి దేవుడ కరుణింపుమయ్యా మూషిక వాహన ముక్కంటి తనయా దోషరహిత దేవా దురిత నివారా మూషిక వాహన ముక్కంటి తనయా దోషరహిత దేవ దురిత నివార విఘ్నేశ్వర స్వామి విద్యా ప్రదాత విఘ్నేశ్వర స్వామి విద్యా ప్రదాత విఘ్న నివారక విజయ సంధాత విఘ్న నివారక విజయ సంధాత విఘ్నేశ్వర స్వామి విద్యా ప్రదాత విఘ్న నివారక విజయ సంధాత విఘ్నేశ్వర స్వామి విద్యా ప్రదాత